सप्तचिरञ्जीविस्तुतिः अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः। सप्तैतान् संस्मरेन्नित्यं मार्कण्डेयमथाष्टमम् जीवेद्वर्षशतं सोऽपि सर्वव्याधिर्विवर्जितः। इति सप्तचिरञ्जीविस्तुतिः। सप्तचिरञ्जीविस्तुतिः अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः। सप्तैतान् संस्मरेन्नित्यं मार्कण्डेयमथाष्टमम् जीवेद्वर्षशतं सोऽपि सर्वव्याधिर्विवर्जितः। इति सप्तचिरञ्जीविस्तुतिः। सप्तचिरञ्जीविस्तुतिः अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः। सप्तैतान्।